श्रीरङ्गनाथपादुका सहस्रं पद्धति 12 पुष्पपद्धतिः अनुष्टुप् शौरे सञ्चारकालेषु पुष्पवृष्टिर्दिवश्च्युता पर्यवस्यति यत्रैव प्रपद्येतां पदावनीम् इन्द्रवज्र दैवतं मम जाग्रत्रयार्चिता दिव्यदम्पति विहारपादुका पाणिपादकमलार्पणात्तयोर्या भजत्यनुदिनं सभाजनं प्रमिदाक्षर तव रङ्गराजमणिपादुतदो विहितार्हणः सुरसरिपयसा अवतंसचन्द्रकलया गिरिशो नवकेतकीदलमिवार्चयति इन्द्रवज्र कुसुमेषु समर्पितेषु भक्तास्त्वयि रङ्गेश पदावनिप्रदीमः षठकोपमुनेस्त्वदेकनाम्नः सुभगं यत्सुरभित्वमस्य नित्यम् उपजाति पदे परस्मिन् भुवने विधातुः पुण्याः प्रसूनाः पुलिने सरैवाः मध्ये च पादावनि सह्यसिन्दोरासि चतुस्थानमिवार्चनं ते तवैव रङ्गेश्वरपादरक्षे सौभाग्यमव्याहतमाप्तुकामाः सुरद्रुमाणां प्रसवै सुजातैरभ्यर्चयन्त्यप्सरसो मुहुस्थां निवेशितां रङ्गपदे पदाब्जे मन्ये सपर्यां मणिपादरक्षे त्वदर्पणादापदितामपश्यद्गाण्डीव धन्वा गिरिशोत्तमाङ्गे वसन्ततिलकम् पत्राणि रङ्गनृपतेर्मणिपादरक्षे द्वित्राण्यपि त्वयि समर्प्य विभूतिकामाः पर्यायलब्धपुरुहूतपदाशचीनां पत्राङ्कुराणि विलिखन्ति पयोधरेषु निर्वर्तयन्ति तव ये निचितानि पुष्पैर्वैहारिकाण्युपवनानि वसुन्धरायां कालेन ते कमललोचन पादरक्षे क्रीडन्ति नन्दनवने कृदिनः पुमांसः अर्चन्ति ये मुरभिदो मणिपादरक्षे भावात्मकैरपि परं भवतीं प्रसूनैः मन्दारधाम सुभगैर्मुकुटैरसज्रं वृन्दारकाः सुरभयन्ति पदं तदीयम् अस्पृष्टदोषपरिमर्शमलं ह्यमन्यैर्हस्तापचेयमखिलं पुरुषार्थवर्गं चित्रं जनार्दनपदावनि साधकानां त्वय्यर्पिता सुमनसः सहसा फलन्ति वन्दारुभिः सुरगणैस्त्वयि सम्प्रयुक्ता माला विभाति मधुसूदनपादरक्षे विक्रान्तविष्णुपदसंश्रयबद्धसख्या भागीरथीव परिरम्भणकाङ्क्षिणीते ये नाम रङ्गनृपतेर्मणिपादुके त्वामभ्यर्चयन्ति कमलैरधिकर्तुकामाः आरोपयत्यवहिता नियधिक्रमात्तान् कल्पान्तरीय कमलासनपत्रिकासु त्वय्यर्पितानि मनुजैर्मणिपादरक्षे दूर्वाङ्कुराणि
सुलभान्यथवा तुलस्यः साराधिका सपदि रङ्गनरेन्द्रशक्रिया संसारनागदमनौषधयो भवन्ति आराध्य नूनमसुरार्दनपादुके त्वामामुष्मिकाय विभवाय सहस्रपत्रैः मन्वन्तरेषु परिवर्तिषु देवि मर्त्याः पर्यायदः परिणमन्ति सहस्रनेत्राः धन्यैस्त्वयि त्रिदशरक्षकपादरक्षे पुष्पाणि काञ्चनमयानि समर्पितानि विस्रंसिना विनमदो गिरिशोत्तमाङ्गा दारग्वधेन मिलितान्यपृथक् भवन्ति विश्वोपसर्गशमनं त्वयि मन्यमानैर्वैमानिकैः प्रणिहितं मणिपादरक्षे पद्मासहाय पदपद्मनखार्चिषस्ते पुष्पोपहारविभवं पुनरुक्तयन्ति नाकौकसां शमयितुं परिपन्थिवर्गान् नाधे पदं त्वयि निवेशयितुं प्रवृत्ते त्वत्संश्रितां विजहदस्तुलसीं वमन्ति प्रस्थान काकलरवान् प्रथमं द्विरेफाः रङ्गेशपादपरिभोग सुजातगन्धां सम्प्राप्य देवि भवतीं सह दिव्यपुष्पैः नित्योपदर्शितरसं न किलाद्रियन्ते नाभिः सरोजमपि नन्दनचञ्चरीकाः प्रागेव काञ्चनपदावनि पुष्पवर्षात् संवर्तिते शमिददैत्यभयैः सुरेन्द्रैः पद्मे क्षणस्य पदपद्मनिवेशलाभे पुष्पाभिषेकमुचितं प्रतिपद्यसे त्वं मालिनि दिशि दिशि मुनिपत्न्यो दण्डकारण्यभागे न जहदि बहुमानान्नूनमद्यापि मूलं रघुपतिपदरक्षे त्वत्परिष्कारहेतोरपचितकुसुमानामाश्रमानोकहानां कटयसि परिपूर्णान् कृष्णमेघप्रचारे कृतिभिरुपहृतैस्त्वं केतकी गर्भपत्रैः वरतनु परिणामाद्वामदश्यामलानां प्रणदि समयलग्नान् पादुके मौलिचन्द्रान् परिचरणनियुक्तैः पादुके रङ्गभर्तुः पवनतनयमुख्यैरर्पितां त्वत्समीपे विनद विधिमुखेभ्यो निर्विशेषां द्विरेफाः कथमपि विभजन्ते काञ्चनीं पद्मपङ्क्तिं विधिशिवपुरुहूदस्पर्शितैर्दिव्यपुष्पैस्त्वयि सह निपतन्तस्तत्तदुद्यानभृङ्गाः मधुरिपुपदरक्षे मञ्चुभिः स्वैर्निनादैरविदितपरमार्थान्नून मध्यापयन्ति प्रशमयदि जनानां सञ्ज्वरं रङ्गभर्तुः परिसरचलितानां पादुके चामराणाम् अनुदिनमुपयादैरुद्धितं दिव्यपुष्पैर्निगमपरिमलं ते निर्विशन् गन्धवाहः अखिलभुवनरक्षानाटिकां दर्शयिष्यन्ननिमिषतरुपुष्पैरर्चिते रङ्गमध्ये
अभिनयमनुरूपं शिक्षयत्यात्मना त्वां प्रथमविहितलास्यः पादुके रङ्गनाथः अगलितनिजरागां देवि विष्णोः पदं तत्त्रिभुवनमहनीयां प्राप्य सन्ध्यामिव त्वां भवति विबुधमुक्तैः स्पष्टतारानुषङ्गं परिसरपतितैस्ते पारिजातप्रसूनैः मन्दाक्रान्त व्यञ्जन्त्येदे विभवमनघं रञ्जयन्तश्रुतीर्नः प्राध्वं रङ्गक्षितिपदिपदं पादुके धारयन्त्याः नादैरन्तर्निहितनिगमैर्नन्दनोद्यानभृङ्गा दिव्यैः पुष्पैः स्नपितवपुषो देवि सौस्नादिकास्ते किं पुष्पैः तुलसीदलैरपि कृतं दुर्वापि दूरे स्थिता त्वत्पूजासु मुकुन्दपादुकृपया त्वं कामधेनुः सदा प्रत्यग्राहृददर्भपल्लवलवग्रासाभिलाषोन्मुखी धेनुस्तिष्ठतु सा वसिष्ठभवनद्वारोपकण्ठस्थले गीति चूडारग्वधरजसा चूर्णस्नपनं विधायते पूर्वं रङ्गेशपादुके त्वामभिषिञ्चति मौलि गङ्गया शम्भुः इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे पुष्पपद्धतिर्द्वादशी। ॐ